मम पूजाः बुद्धस्य कृते भवन्ति। वयम् इदानीं कल्याणी नाम नगरे कल्याणी विहारे सन्ति। कल्याणी नाम विहारं किमर्थाय एतादृशक्रमेण ज्येष्ठः भवति। अस्माकं सम्यक् सम्बुद्धः अत्र आगत्य चूलोदर महोदर कुमारभ्यां कृते धर्मं देशयित्वा ते समाधिं कृतवान्। तत् समाधिं कृत देशनं कृत माणिक्य आसन्दः अत्र निधाने अस्ति। धातुरूपेण अस्ति। तत् सम्यक् सम्बुद्धः तत्र उपविश्य अस्माकं कृते धर्मं देशनं कृत्वा अस्ति। तथा अस्माकं सम्यक् सम्बुद्धः तत् अवस्थायां स्नात्वा तस्य वस्त्रं प्रक्षाल्य अत्र एकत्र स्थापितवान् इति अपि एकः कथा अपि अत्र सन्ति।